ओम श्री परमात्मने नमः। गीताभ्यासे 12-16 अनपेक्षशुचिर्दक्षः। अनपेक्षशुचिर्दक्ष उदासीनो गतव्यथः। पदच्छेदे अनपेक्षः शुचिः दक्षः उदासीनः गतव्यथः। सर्वारंभपरित्यागी यो मद्भक्तः स मे प्रियः। पदच्छेदे सर्वारंभपरित्यागी यः मद्भक्तः सः मे प्रियः। वाक्यांशः विश्लेषणम्। I have the columns here. अनुक्रमाङ्कः कर्तृपदीयाः कर्मपदीयाः अन्ये सुबन्तः विधेयाः अव्ययान् कृदन्ताः तिङन्ताः। यः अनपेक्षः शुचिः दक्षः उदासीनः गतव्यथः सर्वारम्भपरित्यागी भवति सः मद्भक्तः मे प्रियः भवति। अन्वेषः शब्दाभ्यासः। यः अनपेक्षः शुचिः दक्षः उदासीनः गतव्यथः सर्वारम्भपरित्यागी भवति। यः यत् सर्वनाम अत्र पुल्लिङ्गं प्रथमा एकवचनम्। अनपेक्षः अनपेक्ष विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं। न अपेक्षा यस्य सः अनपेक्षः न बहुव्रीहि अपेक्षा एक्सपेक्टेशन। शुचिः शुचि विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं। शुचि एडजेक्टिव शुच की क्लीन प्योर क्लियर। सकलहंसगुणं शुचिमानसं वाइट अथ हिमशुचिभस्मभूषितं ब्राइट रिस्प्लेंडेंट प्रभवति शुचिर्बिंबोद्ग्राहे मणिर्न मृदां क्षयः। वर्चुअस पायस होली शुचि अनडिफाइल्ड अनसलीड अयतु वेत्सि शुचिव्रतमात्मनः पथः शुचेर्दर्शयितार ईश्वराः। शुचेः पदः पथः दर्शयितारः ईश्वराः। ईश्वर are those who show the path to piousness, virtuosity. दक्ष अलर्ट विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनम्। उदासीनः उदासीन विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनम्। उदास उत आस धातोः क्तविशेषणम् उदासीन उदासीन पास्ट पार्टिसिपल। इनडिफरेंट अनकंसर्न एपथेटिक पैसिव उदासीनवत् आसीनम। दिस इज फ्रॉम भगवद गीता 9:9। तद्दर्शनमुदासीनं त्वामेव पुरुषं विदु। Taking no part in the creation of the material universe. See Sankhya. गतव्यथः गतव्यथ विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं। गताः व्यथाः यस्मात् सः गतव्यथः बहुव्रीहि अथवा गतं व्यथनं यस्मात् सः गतव्यथः बहुव्रीहि। व्यथा व्यथ भावे अंग पेन एगनी एंग्विश। सर्वारंभ परित्यागी सर्वारंभ परित्यागिन विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं। सर्वेषाम् आरम्भाणां परित्यागः अस्य अस्ति इति सर्वारंभ परित्यागी भवति। भू धातोः लटि प्रथमपुरुषः एकवचनं। भू सत्तायां टू एक्सिस्ट टू बिकम टू बी टू हैपन भ्वादि प्रथमगणीयः परस्मैपदी अकर्मकः सेट। सः मद्भक्तः मे प्रियः भवति। सः तत् सर्वनाम पुल्लिङ्गं प्रथमा एकवचनं। मद्भक्तः मद्भक्त विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं। मम भक्तः इति मद्भक्तः षष्ठी तत्पुरुषः। मे अस्मत् सर्वनाम षष्ठी एकवचनं। प्रियः प्रिय डियर विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनम्। अन्वयार्थः ओवरऑल मीनिंग। यः अनपेक्षः शुचिः दक्षः उदासीनः गतव्यथः सर्वारम्भपरित्यागी भवति। ही who expects nothing अनपेक्षः, who is pure शुचिः, watchful दक्षः, उदासीनः indifferent, गतव्यथः unruffled, and सर्वारम्भपरित्यागी who renounces all initiative। सः मद्भक्तः मे प्रियः भवति। सच डिवोटी
is dear to me. छंदो विश्लेषण अनपेक्ष शुचिदक्ष अष्टाक्षराणि शुचिर्दक्ष एतेषां मात्राः एका द्वे द्वे उदासीनो गतव्यथा अष्टाक्षराणि गतव्य एतेषां मात्राः एका द्वे एका सर्वारंभ परित्यागी अष्टाक्षराणि परित्या एतेषां मात्राः एका द्वे द्वे योमद्भक्तः समे प्रियः अष्टाक्षराणि समे प्रि एतेषां मात्राः एका द्वे एका अस्मिन् द्वादशाध्याये षोडशे श्लोके अनुष्टुप् छन्दः स्वाध्यायः notes of self study. There are 6 more virtues here, now making the total 20. The word udasinaha is from udas, ut plus as. Note, ut means above and as means to sit, to take position. So udas, ut plus as means to take a seat above, aloof, to stay aloof, to look at oneself also from a third person's perspective, to be judgmental about oneself. Isn't that interesting? Delving into the meaning etymologically brings forth a very interesting meaning, almost a revelation. Why or how is Sarvarambha Prityagi a virtuosity? One who does not do Sarvarambha Prityaga makes beginnings, makes undertakings, makes sankalpaha, resolutions. But see, nahya sanyasa sankalpo yogi bhavati kaschana. Sankalpaha means mental resolve. No one, nahi, kaschana, no one who has not given up making resolutions, asanyasa sankalpaha, can become a yogi. Na bhavati, yogi na bhavati. Making resolutions means saying to oneself, now I shall do this. That is ego. Having ego cannot be virtuous. Being Sarvarambha Prityagi is being Sanyasa Sankalpa and is being yogi. So let us try to be yogi. Shubhamastu.